श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्धामि भगवद्गीते भगवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्धमि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्धामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्धामि भगवद्गीते भगवद्वेषिणीं श्रीमद्भगवद्गीता <ईकियाने> प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्धमि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बा त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बात्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं श्रीमद्भगवद्गीता प्रार्थने पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रन्थितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणिं भगवतीम् अष्टादशाध्यायिनीम् अम्बा त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्